तापि तरुणातपं करुणया हरन्ति नृणां भङ्गुरतनुत्विषां बलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने काव्यभेद निरूपणस्य प्रकरणं विचार्यमानं वर्तते। पंडितराजेन काव्यस्य चत्वारः प्रकाराः उक्ताः। तत्र उत्तमोत्तम काव्यं प्रथमः प्रकारः वर्तते यत्र चमत्कारिणः व्यङ्ग्यार्थस्य वाच्यापेक्षया प्राधान्यं भवति। द्वितीयः काव्यप्रकारः उत्तमपदेन उक्तः यत्र व्यङ्ग्यार्थः चमत्कारी भवति किन्तु वाच्यार्थं प्रति उपसर्जनीभूतः भवति। चमत्कारिणः व्यङ्ग्यस्य अपेक्षया वाच्यसाधकत्वेन अंगता भवति, वाच्यस्य प्राधान्यं भवति। एवं अप्रधान चमत्कारी व्यङ्ग्यकं काव्यम् उत्तमम्। तृतीयः काव्यप्रकारः मध्यम शब्देन अभिहितः यत्र शब्दार्थ निष्ठाः अलंकाराः प्राधान्येन भवन्ति किन्तु शब्द चमत्कृत्यपेक्षया अर्थस्य चमत्कृतिः अपेक्षया अर्थालंकारे एव अर्थालंकार चमत्कृतौ एव उत्कर्षः भवति। चतुर्थः प्रकारः अधमनामा व्यपदिष्टः यत्र अर्थचमत्कृत्युपस्कृता शब्दचमत्कृतिः प्रधानं भवति। अर्थचमत्कृतेः अपेक्षया शब्दजन्या चमत्कृतिः अलंकृत शब्दजन्या चमत्कृतिः प्रधानं भवति। इत्थं एषु चतुर्षु काव्यप्रकारेषु अर्थचमत्कृतिः भवति। क्वचित् व्यङ्ग्यार्थचमत्कृतिः, क्वचित् वाच्यार्थचमत्कृतिश्च
एवं काव्यस्य चतुर्षु भेदेषु प्रतिपादितेषु एका शंका जायते यत् काव्यस्य पंचमः अपि भेदः संभवति यत्र अर्थजन्या चमत्कृतिः न भवति। तर्हि अर्थजन्या या चमत्कृतिः तेन तया चमत्कृत्या शून्या केवला शब्द चमत्कृतिः यत्र भवति तत्र काव्यस्य पंचमः प्रकारः अपि स्वीकर्तुं शक्यते। तस्य पंचमः प्रकारस्य उदाहरणं किं भविष्यति? तत्र उदाहरण रूपेण उच्यते ग्रंथे केवलः निर्देशः क्रियते एकाक्षराणि पद्यानि कानिचित् भवन्ति संपूर्णं पद्यम् एकेनैव अक्षरेण निर्मितं भवति। यथा ननो नुन्नुनो इत्यादि भारवेः काव्ये एवं माघादि काव्ये एकाक्षराणि पद्यानि सन्ति। तत्र शब्दजन्या एव चमत्कृतिः वर्तते। तत्रापि अर्थः भवति किन्तु अर्थजन्या चमत्कृतिः वस्तुतः तत्र न भवति। अतः अर्थचमत्कृति सामान्य शून्या शब्दमात्र चमत्कृति ही एकाक्षर पद्ये एवं च यमकालंकारः भवति। तो यमकालंकारस्य अनेके भेदाः सन्ति। स्वरव्यञ्जनयोः क्रमेण आवृत्तिः यमकालंकारः उच्यते। यथा नवपलाश पलाश वनम, तो पलाश पलाश इति, तो पलाश इति पूर्वपदे या स्वरव्यञ्जनानाम् आनुपूर्वी वर्तते सैव द्वितीये पलाशपदे अस्ति। एवं च कदाचित् पद्यस्य अर्धभाग एव यमक घटितः भवति। पुनश्च पूर्वार्धः यः पद्यस्य भवति तस्य आवृत्तिः उत्तरार्धे भवति। अतः अर्धावृत्ति नामकं यमकं तत्र भवति। एवं क्वचित् पद्यावृत्ति नामकं यमकं प्रथमं पद्यं यथा भवति तथैव द्वितीयं पद्यम् अपि भवति। यथा जानकी हरण महाकाव्ये अस्ति चक्रे रणं वानरकान्तिकारी, चक्रे रणं वानरकान्तिकारी, पुनश्च अस्ति चक्रे रणं वानरकान्तिकारी, चक्रे रणं वानरकान्तिकारी। तो अर्धावृत्ति
यमकम् अस्ति पद्यस्य पूर्वम् अर्धं यथा वर्तते तथा उत्तरमपि अर्धम् अस्ति। अत्रापि कश्चन अर्थः तु भवत्येव, किन्तु अर्थे कवेः तात्पर्यं न भवति। वस्तुतः यमक योजनायामेव कवेः तात्पर्यं भवति। त अर्धावृत्ति यमकादौ अपि शब्दजन्या एव चमत्कृतिः भवति, अर्थजन्या चमत्कृतिः लेशतोपि न भवति। एवं चित्रबन्धरूपाः काव्यप्रकाराः दृश्यन्ते। लिपिरूपाणां वर्णानां तथा सन्निवेशः पद्ये भवति, येन लिपिरूपाः वर्णाः यदि यथाक्रमं न्यस्यन्ते तदा ते खड्गाकारतां, पद्माकारतां, मूर्जाकारतां वा बिभ्रति। एवं खड्गबन्धः, बाणबन्धः, मूर्जबन्धः, पद्मबन्धः इत्यादयः अनेके सन्ति बन्धाः। तो चित्रालंकारः तत्र स्वीक्रियते। तो चित्रालंकार विशिष्टाः शब्दाः पद्यरूपाः शब्दाः भवन्ति। इत्थं एकाक्षर पद्ये अर्धावृत्ति यमके पद्मबन्धादौ च केवला शब्दजन्या चमत्कृतिः भवति, अर्थजन्या चमत्कृतिः तत्र लेशतोपि न भवति। अतः एकाक्षरादि रूपं यत् काव्यं वर्तते तस्य पंचम प्रकारता संभवति। पूर्वविचारितेषु चतुर्षु प्रकारेषु अर्थचमत्कृतिः अपि भवति। अर्थचमत्कृतेः शून्यत्वं न भवति। एतत्तु अन्यत् वर्तते यत् अर्थचमत्कृतिः कदाचित् प्रधानभूता भवति, कदाचित् शब्दापेक्षया अप्रधानभूता भवति। अतः एकाक्षरादि काव्यस्य पंचम प्रकारः अपि संभवति। एवं काव्ये चतुर्विधत्वम् एव कथं प्रतिपादितं तत्र पंचमविधत्वम् अपि काव्यस्य पंचमी अपि विधा संभवति इति पूर्वपक्षः ग्रंथे उपस्थापितम्। तत्र उत्तरं दीयते कि वस्तुतः एकाक्षरादि पद्यं काव्यमेव नास्ति। काव्यस्य लक्षणं कृतं वर्तते रमणीयार्थ प्रतिपादकः शब्दः काव्यम्। एकाक्षरादि रूपाणि यानि पद्यानि भवन्ति तत्र लेशतोपि चमत्कृतेः अजननात् अर्थः रमणीयः न भवति। अर्थः
लोकोत्तराह्लादजनक भावना विषयः न भवति। लोकोत्तराह्लादजनक भावना विषयता यस्मिन् अर्थे भवति स एव रमणीयः। एकाक्षरादि पद्येषु तु अर्थस्तथा न भवति, अतः तत्र काव्यलक्षणम् एव न गच्छति। अतः तत्र काव्यत्वम् एव न स्वीक्रियते। काव्यपदेन एकाक्षरादि न वाच्यं। काव्यपदस्य मुख्यार्थः एकाक्षरादि नास्ति। तत्र काव्यशब्दः भाक्तः वर्तते, लाक्षणिकः वर्तते। काव्यशब्दस्य मुख्यार्थः एकाक्षरादि पद्यं नास्ति। अतएव अग्रे उच्यते यद्यपि यत्र अर्थ चमत्कृति सामान्य शून्या शब्द चमत्कृति अर्थस्य अर्थजन्याजा वर्तते चमत्कृति तस्याः सामान्येन चमत्कृतित्वेन अर्थजन्य चमत्कृतित्वेन शून्या रहिता शब्द चमत्कृति शब्दजन्या चमत्कृति भवति। तत् पंचमम् अधमाधममपि काव्यविधासु गणयितुम् उचितम्। अधमं काव्यं तु उक्तम्, किन्तु अधमाधमम् अधमाधमनामकम् अपि पंचमं काव्यं गणयितुम् उचितं वर्तते। यथा एकाक्षर पद्य अर्धावृत्ति यमक पद्मबंधादि अस्ति। तथापि रमणीयार्थ प्रतिपादक शब्दतारूप काव्य सामान्य लक्षणानाक्रांततया अस्माभिः काव्यत्वेन न गणितम्। रमणीयार्थस्य प्रतिपादकः यः शब्दः तस्य भावः रमणीयार्थ प्रतिपादक शब्दता तद्रूपं यत् वर्तते काव्यस्य सामान्य लक्षणम् अर्थात रमणीयार्थ प्रतिपादक शब्दत्व रूपं यत् लक्षणं वर्तते तेन अनाक्रांततया तेन अव्याप्ततया तत्र काव्यत्वम् अस्माभिः न गणितम्। तो वस्तुतः काव्यत्वाभावेन तत्र काव्यत्वस्य अभावः भवति। तस्मात् केवलं प्राचीनाः ये कवयः सन्ति भारवी प्रभृतयः अन्ये ते वस्तुतः ये सन्ति माघादयः ते केवलं प्राचीनां परम्पराम् अनुरन्धानैः अनुसरद्भिः माघादिभिः तत्र तत्र काव्येषु तेषु तेषु शिशुपालवधादिषु काव्येषु निबद्धम् अस्ति एकाक्षर पद्यादि। तो निबद्धम् अपि वर्तते यद्यपि तथापि न अस्माभिः गणितम्। अस्माभिः तादृशम् एकाक्षर पद्यादि काव्यत्वेन न गणितं न स्वीकृतम्। अस्माकं मते तत्र काव्यत्वं नास्ति, वस्तुस्थितेः एव अनुरुध्यत्वात्।
वस्तु स्थिति ही वास्तविकता वर्तते, वस्तुनः मर्यादा वर्तते, यत वास्तविकी स्थिति ही वर्तते जत तेषु वस्तुतः रमणीयार्थ प्रतिपादकत्वं, रमणीयार्थ प्रतिपादक शब्दत्वं नास्ति। अतः यथार्थता अस्माभिः अनुसृता, वस्तु स्थिति ही एव अस्मान् अनुरुणद्धि, यत तेषु एकाक्षर पद्यादिषु काव्यत्वं न स्वीकरणीयम्। अतः अर्थ चमत्कृति शून्या यत्र शब्दार्थ चमत्कृति भवति तत्र पंचमः अधमाधम नामकः प्रकारः स्वीकर्तुं न शक्यते, यतो हि अत्र काव्यस्य प्रकाराः निरूपयितुम् अभीष्टाः सन्ति, तत्र तु काव्यत्वम् एव नास्ति। अतः पंचमः भेदः काव्यस्य न संभवति। इत्थं रसगंगाधर कृता काव्ये पंचधात्वस्य पंचप्रकारत्वस्य निराकरणं कृतं। काव्ये पंचधात्वं निराकृतं, काव्यस्य पंचमः एतादृशः प्रकारः न भवितुम् अर्हति। पुनः मम्मटादयः काव्ये त्रिधात्वम् एव स्वीकुर्वन्ति, काव्यस्य त्रयः एव भेदाः इति तेषां मतं वर्तते। ध्वनिकाव्यं, गुणीभूत व्यंग्यकाव्यं, चित्रकाव्यं च। तत्र चित्रकाव्यस्य भेदद्वयं स्वीकृतम्, अर्थचित्रं शब्दचित्रं च। अतः काव्यस्य त्रयः एव भेदाः सन्ति। इति मम्मटस्य सम्मतं ग्रंथकारः अग्रे प्रतिपादयति। केचित् मम्मटादयः इमान् चतुरः अपि भेदान् अगणयन्तः, इमान् मया प्रोक्तान् उत्तमोत्तमादीन् चतुरः अपि भेदान् न गणयन्तः, न स्वीकुर्वाणाः। उत्तम मध्यमाधम भावेन त्रिविधमेव काव्यम् आचक्षते। उत्तमं ध्वनिकाव्यं, मध्यमं गुणीभूत व्यंग्यकाव्यम्, अधमं च चित्रकाव्यम् इति त्रिविधम् एव काव्यं ते आचक्षते वदन्ति। कथं त्रिविधमेव? तत्र अर्थचित्र शब्दचित्रयोः अविशेषेण अधमत्वम् उक्तं वर्तते। शब्दचित्रेपि अधमत्वम्, अर्थचित्रेपि अधमत्वं वर्तते। यतो हि चित्रत्वम् अस्ति, तत्र अलङ्कारजन्या चमत्कृति भवति। शब्दचित्रे अलंकृतः शब्दः चमत्कारी भवति, अर्थचित्रे
अर्थः चमत्कारी भवति। काव्यस्य शरीरं तु शब्दार्थो वर्तते तन्मते शब्दार्थयोः तुल्यत्वेन तद्गत चित्रत्वेन काव्यस्य एकः एव भेदः स्वीकरणीयः इति मम्मटस्य आशयः वर्तते। तत्र शब्दचित्रस्य उदाहरणं प्रसिद्धम् अस्ति। ये काव्यप्रकाशम् अधीयते अधीतवन्तो वा ते जानन्ति स्वच्छन्दोच्छलदच्छकच्छकुवरच्छाते तराम्बुच्छटा मूर्छन् मोह महर्षि हर्ष विहित स्नानाहनिकाहनायवः भिद्या दुद्य दुदार दरदुर्दरी दीर्घा दरिद्रद्रुम द्रोहोद्रेक महोर्विमे दुर्मदा मंदाकिनी मंदताम्। अत्र शब्दचित्र नामकम् अधमं काव्यं काव्यप्रकाशकृता उक्तम्। चित्रम् इत्यस्य वर्तते गुणालंकार युक्तम्, अर्थात गुणाभिव्यंजकाः शब्दाः यत्र भवन्ति एवं च अर्थाः भवन्ति एवं अलंकाराश्च भवन्ति। तो गुणालंकार युक्तम् एव काव्यं चित्रम् उच्यते। चित्र शब्दस्य आश्चर्यम् इति अर्थः। एतादृश काव्य दर्शनेन आश्चर्यं सहृदये विस्मयः भवति कि कथं शब्द योजना एवं कृता। कवेः शब्द योजना चातुरी चमत्कृतिं जनयति। एवं अर्थे कथम एतादृशः अलंकारः नियोजितः इति अर्थालंकारः चमत्कृतिं तत्र जनयति। एवं विस्मयजनकत्वेन चित्रमिति नाम तत्र ध्वन्यालोके तु उक्तं वस्तुतः काव्यस्य एतत् चित्रं वर्तते। यथा कस्यचित् पुरुषस्य कैमरा मध्ये चित्रं भवति, स पुरुषः वस्तुतः नास्ति, तथैव चित्रं वस्तुतः काव्यं नास्ति। काव्यस्य अनुकारः वर्तते, काव्यस्य प्रतिबिम्बं वर्तते। तो प्रतिबिम्बस्थानीयत्वेन चित्रमिति नाम वर्तते इति प्रतिपादितम् अस्ति। तथास्तु काव्य प्रकाशकृता उक्तं यत् स्वच्छन्दोच्छल दक्ष कच्छ इत्यादि पद्ये अर्थः अपि अस्ति। मंदाकिनी विषयः कविगतः रतिभावः यत्र व्यज्यते यतः भावध्वनिः अस्ति। किन्तु कवेः तात्पर्यं तत्र गंगां प्रति रतौ नास्ति। गंगां प्रति विद्यमानायाः स्वकीयायाः रतेः अभिव्यंजने कवेः तात्पर्यं नास्ति। कवेः तात्पर्यं तु शब्दालंकार योजने भवति। अत्र स्वच्छन्दोच्छल दक्ष कच्छ इत्यत्र छकारादि वर्णानां पुनः पुनः आवृत्तिः अस्ति। अतः एकस्य वर्णस्य असकृत आवृत्तिः वृत्त्यनुप्रासः उच्यते। एवं वृत्त्यनुप्रासस्य चमत्कारिता यत्र अस्ति। एवं ओजो गुणस्य व्यंजकाः एते शब्दाः सन्ति। संयुक्ताः वर्णाः ये सन्ति, छकारादयः ये चच्छकारादयः ये वर्णाः सन्ति, दीर्घः समासः अस्ति। तो ओजो व्यंजकः अत्र शब्दः वर्तते। अतः
शब्दजन्या च मत्कृति प्रधानभूता अस्ति यतः शब्दचित्रम इति काव्य प्रकाश कृता स्वीकृतम। एवं अर्थचित्रस्य उदाहरणं दत्तम। विनिर्गतं मानदमात्ममन्दिरात् भवत्युपसृत्य यदृच्छया पीयं ससंभ्रमेन्द्रद्रुतपातितार्गला निमीलिताक्षीव भियामरावती। अत्र हयग्रीववध नामके इदानीम् अनुपलब्धे महाकाव्ये हयग्रीव नामकस्य असुरस्य प्रभावः वर्णितः वर्तते। तत्र अस्ति हयग्रीवः यदा स्वेच्छयापि स्वगृहात् बहिः निर्गच्छति तदा तत्र कर्णोपकर्णिकया इंद्रः शृणोति यत् स बहिर्निर्गतः। अतः इंद्रः शंकते यत् अयं स्वर्गे आक्रमणं करिष्यति। अतः शीघ्रमेव स स्वर्गस्य मुख्यद्वारस्य कपाटं पिदधाति। तत्र अर्गलां न्यस्यति च। एवं इंद्रः यदा कपाटं पिदधाति झटिति तदा अत्र कल्पना कृता अमरावती या वर्तते सा निमीलिताक्षी इव भवति। निमीलिते अक्षिणी नेत्रे यस्याः सा यथा भयेन काचित् नायिका स्वकीये नेत्रे निमीलयति पिदधाति तथैव अमरावती मन्ये हयग्रीवस्य भयेन कपाटव्याजेन स्वकीय नेत्रे निमीलयति। वस्तुतः अमरावत्यां नेत्रनिमीलनं न संभवति। तथापि नेत्रनिमीलनस्य भयहेतुक नेत्रनिमीलनस्य संभावना अमरावत्यां कृता अस्ति। अतः तत्र उत्प्रेक्षालंकारः वर्तते। ईसा उत्प्रेक्षा या अस्ति सा एव अत्र चमत्कारिणी वर्तते। अतः उत्प्रेक्षालंकारालंकृतः यः वाच्यार्थः तस्य एव चमत्कृति जनकता अस्ति। अतः अत्र अर्थचित्रत्वं स्वीक्रियते। विनिर्गतं मानदमात्ममन्दिरात् इति पद्यम् अर्थचित्रस्य उदाहरणम् अस्ति। अस्य पद्यस्य स्वच्छन्दोच्छलदक्षकक्ष इति पद्यस्य च व्याख्यानं काव्यप्रकाश टीकायां स्पष्टं वर्तते। अत्र तु पंडितराजेन संकेतः कृतः अस्ति। अतः अत्र तस्य अभिप्रायमात्रं प्रतिपाद्यते।
अप्पयि दीक्षितेन अर्थचित्रस्य उदाहरणं चित्रमीमांसायाम् इदं पद्यं दत्तम् अस्ति। सच्छिन्नमूलः क्षतजेन रेणुः तस्योपरिष्टात् पवनावधूतः अंगारशेषस्य हुतासनस्य पूर्वोत्थितो धूमैवाव भासे। अस्य अभिप्रायः वर्तते यत् युद्धं भवति, तस्मिन् युद्धे अश्वादीनां खुरादिभिः उत्थापितः महान् रेणुः, महान् धूलिपुञ्जः आकाशे उत्पतति। पृथिव्यां रक्तधारा प्रभवति। एवं रक्तधारा प्रवाहात् पूर्वं भूमेः रेणुपुञ्जः आकाशे उत्थितः, किंतु यदा रक्तपातः जातः तदा धूलिपुञ्जस्य मूलं छिन्नम्। एवं स रेणुः धूलिपुञ्जः यः रेणुः वर्तते स क्षतजेन छिन्नमूलः अस्ति। अतः स प्रतीयते यत् मन्ये स अग्नेः धूम इव वर्तते। कस्य अग्नेः? तो अंगारशेषस्य। यस्मिन् हुताशने अग्नौ जलम निपातितं त अंगा अवभासे। तस्य योद्धुः उपरिष्टात् अस्ति छिन्नमूलः। छिन्नं मूलं यस्य स छिन्नमूलः केन? तच्छतजेन। क्षतजं नाम रक्तं, तेन रक्तेन छिन्नं मूलं यस्य स रेणुः। एवं तस्य योद्धुः उपरिष्टात् पवनावधूतः, पवनेन वायुना संचालितः भ्रमितः स अंगारशेषस्य, अंगाराः एव शेषाः यस्य तस्य हुताशनस्य पूर्वोत्थितः यः धूमः स इव अवभासे। इवावभासे, अवबभासे। सुशोभितः। एवं छिन्नमूले पवनावधूते रेणौ अंगारशेषस्य हुतासनस्य यः पूर्वोत्थितः धूमः तस्य सादृश्यम् अत्र संभावितम् अस्ति। मन्ये अत्र इव शब्दः संभावना परः वर्तते। अतः अत्र उत्प्रेक्षा अलङ्कारः स्वीकर्तुं शक्यते, अथवा धूमः इव अवभाषे इति मतान्तरेण उपमापि स्वीकर्तुं शक्यते। यद्भवतु अत्र अन्यद् विचारणीयं भवति, किन्तु अत्र उत्प्रेक्षारूपः उपमारूपश्च
उपमा रूपो वाजः वर्तते अलंकारः तेन विशिष्टः जः रेणुरूपः जः वाच्यार्थः वर्तते स एव चमत्कारी अस्ति। अतः अर्थचित्रम् अत्र स्वीक्रियते। इत्थं विनिर्गतं मानदम् इत्यत्र सच्छिन्नमूलः इत्यत्र च अर्थचित्रत्वम् अस्ति। स्वच्छन्दोच्छल दच्छ कच्छ इत्यत्र तु शब्दचित्रत्वं वर्तते। इत्थं शब्दांशम् आदाय अर्थांशं च आदाय यद्यपि भेदः अस्ति किन्तु उभयत्र चित्रत्वं वर्तते। अतः चित्र एव तत्र स्वीकृतम्। अधमत्वेन एतद्वयं शब्दचित्रम् अर्थचित्रं च गृहीतम्। एवं मम्मटमते काव्यस्य त्रयः एव प्रकाराः भवन्ति। किन्तु पंडितराजः वदति यत् अत्र सहृदयाः प्रष्टव्याः। किं स्वच्छन्दोच्छल दच्छ इति पद्येन या चमत्कृतिः जन्यते एवं च विनिर्गतम् इत्यादि पद्येन या अर्थजन्या चमत्कृतिः भवति किं तयोः द्वयोः चमत्कृतयोः ऐकाधिकरण्यम् अर्थात समान रूपत्वं किम् अस्ति। नूनमेव सहृदया वदिष्यन्ति यत् अर्थचमत्कृतिः शब्दचमत्कृतेः अपेक्षया उत्कृष्टा यत्र वर्तते। उभयोः चमत्कृत्योः ऐकाधिकरण्यं तुल्यत्वम् अत्र न संभवति। यतो हि शब्दचित्रं वस्तुतः विद्वत्श्लाघ्यं तथा न भवति। पामरश्लाघ्यं पामराः ये सन्ति मूर्खाः ते शब्दप्रधानम् एतादृशं काव्यं प्रशंसन्ति। ये वस्तुतः सहृदयाः ते शब्द प्रधाने काव्ये वस्तुतः न रमन्ते। अतएव आनंदवर्धनेन उक्तम् अस्ति यत् यमकादि निबंधनं यत् वर्तते काव्ये अनुप्रासालंकार योजनं यत् वर्तते तत्र रसस्य वस्तुतः प्रकाशनं न भवति। तो नानुप्रासः प्रकाशकः एवं जमकादि निबंध अपि प्रमादित्वम् इति ध्वन्यालोके उक्तम्। एतादृशः कवयः प्रमादं कुर्वन्ति यत् रसाभिव्यञ्जनं त्यक्त्वा शब्दालंकार योजने एव मुख्य रूपेण ते रमन्ते। तो शब्दचित्रं पामरश्लाघ्यम् अस्ति किन्तु विद्वत्श्लाघ्यम् एवं च सहृदयश्लाघ्यम् अर्थचित्रं वर्तते। तो अत्र शब्दजन्य चमत्कृत्यपेक्षया अर्थजन्यायाः चमत्कृतेः उत्कर्षः अस्ति। अतः अर्थचित्रमेव मया पंडितराजेन काव्यस्य तृतीय भेदरूपेण गणितं। तत्र मध्यमता स्वीकृता एवं च शब्दजन्या चमत्कृतिः अर्थजन्य चमत्कृत्यपेक्षया प्रधानभूता तत्र सा अधमता स्वीकृता। अतः समान कोट्या चित्रत्वेन काव्यस्य एकः एव अयं प्रकारः इति वक्तुं न शक्यते।
तदेव उच्यते यत् केचित् इमानपि चतुरः भेदान् अगणयन्तः उत्तम मध्यमाधम भावेन त्रिविधम एव काव्यम आचक्षते। तो अधमत्वम तत्र अर्थचित्र शब्दचित्रयोः अविशेषेण सामान्येन अधमत्वं वक्तुम् अयुक्तम्। तत्रार्थचित्र शब्दचित्रयोः अविशेषेणाधमत्वम् अयुक्तं वक्तुं वर्तते, अप्रामाणिकं वर्तते। यत्तारतम्यस्य स्फुटम् उपलब्धेः। शब्दचित्रे अर्थचित्रापेक्षया अपकृष्टा चमत्कृतिः भवति, एवं शब्दचित्रापेक्षया अर्थचित्रे उत्कृष्टा चमत्कृतिः भवति, एवं चमत्कृतौ तारतम्यम् उपलभ्यते। अर्थचित्रे अधिक चमत्कृति जनकता वर्तते, तदपेक्षया न्यून चमत्कृति जनकता शब्दचित्रे अस्ति। तो तारतम्यस्य स्फुटं स्पष्टतया उपलब्धेः अनुभवात्। को हि एवं सहृदयः सन् कः एवं पुरुषः यः सहृदयः सन् सहृदयः भवन् विनिर्गतं मानदमात्ममन्दिरात् सच्छिन्नमूलः क्षतजेन रेणुः इत्यादिभिः काव्यैः एवं च स्वच्छन्दोच्छलदित्यादीनां पामरश्लाघ्यानाम् अविशेषं ब्रूयात्। सच्छिन्नमूलः इत्यादि पद्यम् एवं च स्वच्छन्दोच्छलम् इत्यादि पद्यम् समानम् एव वर्तते, अत्र विशेषः नास्ति इति कः सहृदयः वक्तुम् अर्हति। कश्चनापि सहृदयः एवं वक्तुं न संभवति। एवं स्फुटः वर्तते भेदः, तर्हि पृथक्त्वेनैव स्वीकरणीयं। काव्यस्य तृतीयः प्रकारः अर्थचित्रं स्वीकरणीयम्, एवं च चतुर्थः प्रकारः शब्दचित्रं, यथा च मया रसगंगाधरकृता पूर्वम् उक्तम्। यतो हि स्वच्छन्दच्छल इत्यादीनि यानि पामरश्लाघ्यानि सन्ति काव्यानि, एवं विनिर्गतं मानदं सच्छिन्नमूलः इत्यादीनि यानि सहृदयश्लाघ्यानि पद्यानि सन्ति, तो उभयोः पद्ययोः अविशेषः वर्तते इति कः सहृदयः वदेत्। असहृदयः एव पामरः एव वक्तुं शक्नुयात्। अतः काव्यप्रकाशकृता अनयोः शब्दार्थचित्रयोः अविशेषेण अधमत्वं यत् स्वीकृतं तत्समीचीनं नास्ति। यदि तारतम्यं वर्तते शब्दचित्रे अर्थचित्रे च चमत्कृतेः उत्कर्षः अपकर्षश्च प्रतीयते, चमत्कृतेः भेदः अस्ति, तर्हि भेदे सति एकरूपेण अनयोः गणनं समीचीनं नास्ति। अन्यथा ध्वनिकाव्यस्य गुणीभूतव्यङ्ग्यकाव्यस्य च भेदः कथं स्वीकृतः। तत्र
भवता काव्य प्रकाश कृता विशेषः उपलब्धा। ध्वनि काव्ये आंतरालिकं व्यंग्यम वाच्यापेक्षया प्रधानं भवति, गुणीभूत व्यंग्ये च वाच्यापेक्षया अप्रधानं भवति। एवं आंतरालिके व्यंग्ये प्रधानत्वम अप्रधानत्वम च विशेषः वर्तते। इमम् एव विशेषम् आश्रित्य भवता काव्यस्य भेदद्वयं कृतम्। तथा शब्द चित्रे अर्थचित्रेपि विशेषः लभ्यते, यतो हि अर्थचित्रे शब्दचित्रापेक्षया अधिक चमत्कृति जनकता अस्ति, तो अधिक चमत्कृति जनकत्वम् एव तत्र विशेषः वर्तते। एवं शब्दचित्रे तु तदपेक्षया न्यून चमत्कृति जनकत्वम् अस्ति, तो अयं विशेषः वर्तते, द्वयोः भेदः अस्ति। अतः पृथक् रूपेणैव गणनं कर्तव्यम्। अन्यथा तु ध्वनिगुणीभूत व्यंग्ययोः अपि पृथक्त्वेन स्वीकरणम् उचितं न भवेत्। तदेव उच्यते सत्यपि तारतम्ये एवं शब्दचित्रे अर्थचित्रे च तारतम्ये सत्यपि संभवत्यपि यदि एक भेदत्वं स्वीक्रियते तर्हि कः ध्वनि गुणीभूत व्यंग्ययोः विभिन्न भेदत्वे दुराग्रहः। भवतः ध्वनि गुणीभूत व्यंग्ययोः भिन्न भेदत्वे दुराग्रहः कः वर्तते? तो कीदृशयोः ध्वनि गुणीभूत व्यंग्ययोः? तो ईषदन्तरयोः। ईषत् वर्तते अंतरम भेदः ययोः तयोः। ध्वनि काव्ये गुणीभूत व्यंग्य काव्ये च ईषदेव अंतरम अस्ति, यतो हि आंतरालिके व्यंग्ये ध्वनौ अप्रधानत्वं भवति। एवं च गुणीभूत व्यंग्ये ध्वनि काव्ये व्यंग्ये प्रधानत्वं भवति, एवं च गुणीभूत व्यंग्ये अप्रधानत्वं भवति। चमत्कारित्वं तु उभयत्र वर्तते। आंतरालिके व्यंग्ये ध्वनौ गुणीभूत व्यंग्ये च चमत्कारित्वं चमत्कारजनकत्वं सामान्यं वर्तते, किंतु प्राधान्य रूपं विशेषम् आदाय भवता तत्र भेदः स्वीकृतः। तथैव अत्रापि भेदः करणीयः। अधमत्वेन एकरूपेण द्वयोः काव्ययोः गणनं न कर्तव्यम्। तो एवं तारतम्ये सत्येपि यदि एक भेदत्वं स्वीक्रियते चित्रत्वेन शब्दार्थचित्रयोः एक भेदता स्वीक्रियते, तर्हि ध्वनि गुणीभूत व्यंग्ययोः ईषदन्तरयोः ईषत् अंतरं ययोः तयोः ध्वनि गुणीभूत व्यंग्ययोः विभिन्न भेदत्वे भवतः कः दुराग्रहः? तदपि काव्यद्वयम् एक भेदत्वेन स्वीकरणीयम्। तदपि काव्यम् एक एव अस्ति इति वक्तव्यम् आसीत्। इत्थं पंडितराजेन काव्यस्य पंचमविधत्वस्य निराकरणं कृतम्। एकाक्षरादिपद्ये रमणीयार्थ प्रतिपादकत्वम् एव नास्ति, अतः काव्यलक्षणं तत्र न गच्छति। तो काव्यस्य अत्र भेदाः विवक्षिताः सन्ति।
तत्तु काव्यमेव नास्ति। एकाक्षरादिपद्यम यमक प्रधानम अर्धावृत्ति यमक प्रधानम काव्यम एवं पद्मबंधादि चित्रालंकार प्रधानम काव्यम काव्यम नास्ति। यतः पंचम भेदतायाः अवसरः नास्ति। एवं काव्य भेदे न्यूनत्वम अपि न स्वीकरणीयम कि काव्यम त्रिविधम एव भवति इति न स्वीकरणीयम। यतो हि शब्द चित्रे अर्थ चित्रे च विशेषः उपलभ्यते। इत्थं त्रिधात्वस्यापि निराकरणं कृतं। काव्ये त्रिधात्वं न संभवति। काव्ये तु चतुष्टयमेव चतुर्विधत्वमेव संभवति। यथा मया उक्तं, यथा उत्तमोत्तम काव्ये व्यंग्यं चमत्कारी भवति एवं च वाच्यापेक्षया प्रधानं भवति। उत्तम काव्ये व्यंग्यं चमत्कारी भवति किंतु वाच्यापेक्षया अपधानं भवति। मध्यम काव्ये शब्दजन्यापि चमत्कृति भवति अर्थजन्यापि चमत्कृति भवति किंतु शब्दजन्य चमत्कृत्यपेक्षया अर्थचमत्कृति उत्कृष्टा भवति। तृतीयं यत् अधम काव्यं वर्तते तत्र अपि अर्थचमत्कृति भवति शब्दचमत्कृति भवति किंतु अर्थ चमत्कृतेः अपेक्षया शब्दजन्यायाः चमत्कृतेः प्राधान्यं भवति। अतः तत्र अधमता स्वीकरणीया। इत्थं न काव्ये पंचधात्वम् अस्ति नापि च त्रिधात्वम् अस्ति इति प्रतिपादितम्। अद्य एतावदेव अस्तु।